ॐ महालक्ष्म्यै नमः क्षमस्व क्षमस्वभगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगस्तर्वं मृततुल्यं च निष्फलं सर्वसम्पस्वरूपात्वं सर्वेषां सर्वरूपिणी रासे स्वर्यदिदेवीत्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वतीत्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मत्यलक्ष्मी च भूतले वैकुंठे च महालक्ष्मी ही देव देवी सरस्वती गंगा च तुलसी हा। त्वं च सावित्री ब्रह्मा लोकतः कृष्ण प्राणादि देवी गोलोके राधिका स्वयं रासे रासे स्वरी भुर्णा भुर्णा वने वने। त्वं च बृंदा बृंदावने वने कृष्ण प्रियात्वं भांडीरे चन्द्राचन्दनकानने चम्पकवने सता शृङ्गे च सुन्दरी पद्मावतीपद्मवने मालतीमालतीवने कुन्ददन्तीकुन्दवने सुशीलाकेतकीवने कदम्बमालात्वं देवी कदंबकने राजलक्ष्मी राजगेहे गृहलक्ष्मी गुरुह गृहे गृहे इुक्ता देवता सर्वा मुनयो मनवस्तथा रू रुधुर्नमदना इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पचेत् प्रातरुत्ताया स वै सर्वं लभे ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामती सुप्रियावादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम अपुत्रो लभते पुत्र वैष्णव चिजीविन परुक्त चीद्या यशस्व भ्रष्टराज्यों लभेद्राज्यम भ्रष्टशर्लभते श्रिय हतबंधुर्लभेद बंधु धन भ्रष्टो धनं लभेद कीर्तिनो लभे कीर्ति हीनो लबेद प्रतिष्ठाञ्चलभे ध्रुवं सर्वमङ्गलदं स्तोत्रं शोकसन्तापनासनं हर्षानन्दकरं शाश्वद्धर्ममोक्षसुहृतत्पदम् इति सर्वदेवकृता लक्ष्मीस्तोत्रं सम्पूर्णम् ॐ श्रीमहालक्ष्म्यै नमः